सुप्तामाना भावत्यापाराधीनो हाराहारर्थान् साधयते सुखग्मुसुवापीति पारामाचिकित्साका आत्मानो भवतीन्द्रिया संज्ञामश्चैकारा माता च पुरजिया वृद्धिर्जाशो लोकापक्तिर्लोकाः पचयामानश्चातुर्भिर्धर्मैर्ब्राह्मणं भूनक्ति अर्चाया च दानेन चाजियेयाताया च वधियाताया च जेहावैके च शरामा इमे द्यावा पृथिवी अन्तारेणा हैवा देखां पारामाता काष्ठा च एवं विद्वान् स्वाध्यायामाधीते तस्मात् स्वाध्यायोऽध्येतव्यः। इदं ब्राह्मणम् एकादश काण्डे शतपथ ब्राह्मणं नाम ग्रन्थः वर्तते। वेदस्य विधिभागः वर्तते। विधिर्विधेयस्तर्कश्च वेदः। विधिः मन्त्रभागः। विधिः तस्य ब्राह्मणस्य कृते विधेयः मन्त्रभागः, तर्कः अर्थवादः। विधिर्विधेयस्तर्कश्च वेदः इति पारस्करगृह्यसूत्रे भणितम् आचार्येण पारस्करेण। तत्र स्वाध्याय ब्राह्मणं नाम ब्राह्मणमिदं वर्तते। अस्मिन् ब्राह्मणे स्वाध्यायस्य महिमा वर्णितः वर्तते। महिमा शब्दः पुंस्त्वे पुंसि समायाति। अतः स्वाध्याय प्रशंसा। अथातः स्वाध्याय प्रशंसा प्रिये। प्रिये इत्यस्य संबोधनं कस्य कृते? मैत्रेयी। याज्ञवल्क्यस्य द्वे भार्ये बभूवतुः, कात्यायनी मैत्रेयी च। तो मैत्रेयी ब्रह्मवादिनी आसीत्। ब्रह्मवादिनी ऋषिका आसीत् याज्ञवल्क्यस्य पत्नी। तस्याः कृते इदं प्रोक्तं ब्राह्मणं स्वाध्यायस्य महिमा वर्तते। भवन्तः सर्वे स्वाध्यायं कुर्वन्तु। अनेन स्वाध्यायेन किं भविष्यति? यतोहि प्रातःकाले अस्माकं एकः प्रियः शिष्यः उक्तवान् स्वाध्यायोऽध्येतव्यः। तस्मात् स्वाध्यायोऽध्येतव्याः। तस्मात् अहरहः स्वाध्यायोऽध्येतव्यः। अस्माभिः स्वाध्यायः स्वकुलक्रमानुगता या शाखा वर्तते, अस्माकं स्ववेदस्य अनुकूलेन स्वपदेन स्वकुलपरम्परावाचक शाखा शब्दः ग्राह्यः। स्व अध्यायः अध्यायावच्छिन्नेन अध्यायावच्छिन्नः वेदः। शाखावच्छिन्नो वेदः। अत्र स्वाध्यायः अध्येतव्यः अवगन्तव्यः इति। अनेन स्वाध्यायेन किं भविष्यति? तत्र अस्य महिमानं वर्णयति याज्ञवल्क्यः। युक्तमनः भवति। केन युक्तमनः भवति? स्वाध्यायेन स्वरोक्षरं ब्रह्म। यस्य ब्रह्मणः अत्र प्रक्रिया जगतः प्रक्रिया यतः प्रभवति तस्य तेन ब्रह्मणा युक्तः भवति। तेन युक्तः भवति। तस्मात् पृथक् न भवति, तेन युक्तो भवति। तो जुक्तामाना भावत्यापाराधीनः। अपराधीनः भवति, स्वतन्त्रः भवति, पराधीनः न भवति। सर्वं परवशं दुःखं, सर्वं आत्मवशं सुखं। सर्वं आत्मवशं सुखं। तर्हि अपराधीनः भवति, मुक्तः भवति। केन कारणेन?
स्वाध्यायेन स्वाध्यायो धेतव्यः तस्मात् अस्माभिः शब्द ब्रह्मणः उपासना कार्या ह्यस्तन दिवसे वाक् उपासना मातृदिवसस्य अस्माभिः उपासना कृता सा सरस्वती दैवीं वाचम् अजनयन् तदेवास्तां विश्वरूपाः पशवो वदन्ति तां वाचम् अन्येपि वदन्ति चत्वारि वाक् परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहा त्रीणि निहिता नेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति। तो परावांग मूल चक्रस्था परा या वाणी वर्तते सा मूल चक्रस्था वर्तते परावांग मूल चक्रस्था पश्यन्ति नाभि संस्थिता पश्यन्ति नामिका या वाणी वर्तते सा अस्मासु नाभि स्थिता भवति परावांग मूल चक्रस्था पश्यन्ति नाभि संस्थिता हृदयस्था मध्यमा जया मध्यमा नाम्नी या वाणी वर्तते सा कुत्र वसति हृदय संस्थिता मध्यमा हृदय संस्थिता परावांग मूल वदन्तु भवन्तः परावांग मूल चक्रस्था पश्यन्ति नाभि संस्थिता हृदयस्था मध्यमा जेया कंठगा वैखरी स्मृता सा वैखरी वाणी अस्माकं कंठे भवति कंठतः प्रकीर्णा भवति अस्मिन् जगति अन्येन श्रोतुं या शक्यते सा वैखरी वाणी वर्तते विखरति आचार्य जनार्दन जी विखरति या सा वैखरी वाणी भवति तो तस्याः वाचः स्वाध्यायः अस्माभिः कर्तव्यः मा प्रातः काले भवन्तः सर्वे निषाद प्रतिष्ठात्वा मगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेक मवधीः काममोहितम् इति वाल्मीकिना महर्षिणा स्वतः उद्गीतं तस्य शोकः श्लोकत्वं गतः भवन्तः प्रातः काले अस्य पाठः येन क्रियते अस्य श्लोकस्य वाङ्मयस्य लौकिक वाङ्मयस्य आद्यः श्लोकोऽयं वर्तते अस्य श्लोकस्य पाठमात्रेण मेधाविनी भवति यदि छात्रा करिष्यति मेधाविनी भवति मेधावी छात्रः मेधावी भवति मा जानन्ति भवन्तः सर्वे मा निषाद प्रतिष्ठात्वा मगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेक मवधीः काममोहितम् एकदा वदन्तु तर्हि अहं मोचयामि मा निषाद प्रतिष्ठात्वा क्रौञ्च मिथुनादेक मवधीः काममोहितम्। स्वाध्यायेन किं भवति युक्तमना भवति तेन ब्रह्मणा ईश्वरेण युक्तः भवति युक्तमना भवत्यपराधीनः अर्थान् साधयति अहरहः अर्थान् साधयति यः स्वाध्यायी भवति स किं करोति अहरहः नित्यम् अहरहः नित्यं किं करोति अर्थान् साधयते तर्हि स्वाध्यायेन किं फलं प्राप्यते अस्माभिः अपराधीनः भवति युक्तमना भवति अपराधीनः स्वतन्त्रः भवति युक्तमना भवति अपराधीनः भवति अहरहः अर्थान् साधयते सुखं स्वपिति सुखं स्वपिति सुखेन स्वपिति कथं स्वाध्यायेन सुखं स्वपिति
भवति कः भवति स्वाध्यायेन परम चिकित्सका भवति कस्य कस्य चिकित्सका भवति परम चिकित्सका भवति आत्मनः कस्य आत्मनः चिकित्सका भवति मोचयामि मोचयामि एक ही मंत्र का जो है ये हो गया है ना अथातः स्वाध्याय प्रशंसा स्वाध्याय आत्मानुभवति और एक और है इंद्रिय संयम। अरे सुनो इंद्रिय संयम क्या होता है? इंद्रियों का संयम होता है। ये ताली मत बजा बार बार। ये इंद्रिय संयम थोड़ी हुआ है, ताली तुम्हारे बस में नहीं है। तो इंद्रिय संयम है चैकार। और एक और बात है एक रामता माने आप एकाग्र हो जाते हैं। स्वाध्याय की ये महिमा है कि आप एकाग्र हो, एकारामता भवति, ठीक है ना। और 4 लक्षण और हैं, इसमें तो बहुत व्याख्यान है, तो इतना ही करके तो ये नहीं अब छोड़ देते हैं, कोई दिक्कत नहीं। तो अब आपने सुनिए इतना बस केवल आपने स्वाध्याय ब्राह्मण का आपने कितने लाभ इसमें समझ लिए। 5 तो साक्षात 5 लाभ यहाँ दिखा दिए गए हैं। अब सब खड़े हो जाओ शांति मंत्र से।